त्रिवेणीस्तोत्रम् भक्ता भयत्राणसुबद्धवेणी मत्ताळिगुञ्जन्मकरन्दवेणी श्रीमत्प्रयागे जयति त्रिवेणी लोकत्रयैश्वर्यनिदानवेणी तापत्रयोच्छाटनबद्धवेणी धर्मार्थकामकलनैकवेणि श्रीमत्प्रयागे जयति त्रिवेणी मुक्ताङ्गनामोहनसिद्धवेणी भक्तान्तरानन्दसुबोधवेणी वृत्यन्तरोद्वेगविवेकवेणी श्रीमत्प्रयागे जयति त्रिवेणी दुग्धो पूर्जसुभद्रवेणी नीलाभ्रशोभा ललिताचवेणी स्वर्णप्रभाभासुरमध्यवेणी श्रीमत्प्रयागे जयति त्रिवेणी विश्वेश्वरोत्तुङ्गकपर्दिवेणी विरिञ्चि प्रणतैकवेणी त्रयी पुराणासुरसार्धवेणि श्रीमत्प्रयागे जयति त्रिवेणी माङ्गल्यसम्पत्तिसमृद्धवेणी मात्रान्तरन्यस्थनिदानवेणी परम्परापातकहारिवेणी श्रीमत्प्रयागे जयति त्रिवेणी निमज्जदुन्मज्जमनुष्यवेणी त्रयोदयो भाग्यविवेकवेणी विभवैकवेणी श्रीमत्प्रयागे जयति त्रिवेणी सौन्दर्यवेणी सुरसार्धवेणी माधुर्यवेणी महनीयवेणी रत्नैकवेणी रमणीयवेणी श्रीमत्प्रयागे जयति त्रिवेणी सारस्वताकारविघातवेणी कालिन्दकन्यामयलक्ष्यवेणी भागीरथीरूपमहेशवेणी श्रीमद्प्रयागे जयति त्रिवेणी श्रीमद्भवानी भवनैकवेणी लक्ष्मीसरस्वत्यभिमानवेणी मातात्रिवेणी त्रैरत्नवेणी श्रीमत्प्रयागे जयति त्रिवेणी दशकं स्तोत्रं प्रातिनित्यं पठेन्नरः तस्य वेणीप्रसन्ना स्यात् विष्णुलोकं स गच्छति इति श्रीमच्छङ्कराचार्यविरचितं त्रिवेणीस्तोत्रं सम्पूर्णम्